मानसा देवी स्तोत्रं महेन्द्र उवाचां देवी त्वां स्तोतुमिच्छामि सादीनां प्रवरं परां परात्परं च परमां न हि स्तोतुं क्षमोऽधुना स्तोत्राणां लक्षणं वेदे स्वभावाचानतः परं न क्षमः प्रकृतिं वक्तुं गुणानाम् तव सुव्रते शुद्धसत्त्वस्वरूपा त्वं कोपहिंसाविवर्जिता न च श्यप्तो मुनिस्तेन त्यक्तया च त्वया यत त्वं मया पूजिता सा विश्वजननी च यदादिति दयारूपा च भगिनी क्षमारूपा यदा प्रसू त्वया मे रक्षिता प्राणा पुत्रधारा सुरेश्वरी अहं करोमि त्वां पूजां मम प्रीतिश्च वर्धते नित्यं यदापि पूज्य त्वं भवेत्र जगदम्बिके तदापि तव पूजां वैवर्धयामि पुनः पुनः ये माषाढसङ्क्राञ्च्यां पूजयिष्यन्ति भक्तित पञ्चम्यां मनसाख्यायां मासान्ते वा दिने दिने पुत्रपौत्रोदयस्तेषां वर्धन्ते च धनानि च यशस्विनः यस कीर्तिमन्ते विद्यावन्ते गुणान्विता ये त्वां न पूजयिष्यन्ति निन्दत्यज्ञानतो जना लक्ष्मीहीना भविष्यन्ति तेषां नागभयं सदा त्वं स्वर्गलक्ष्मी स्वर्गे च वैकुण्ठे कमलकलां नारायणांसो भगवान् जरुत्कारुर्मुनीश्वर तपसा तेजसा त्वां च मनसा ससृजे पिता अस्माकं रक्षणायैव तेन त्वं मानसाभिधा मानसा, मानसा देवितुं त्यक्ता चात्मना सिद्धयोगिनी तेन त्वं मानसा देवी पूजिता वन्दिता भवे यां भक्त्या मनसा देवा, पूजायञ्च निशम्बृशं तेन त्वां मानसा देवीं प्रवदन्ति पुराविद सत्वरूपा च देवी त्वं श यो हि यद्भावयेन्नित्यं शतं प्राप्नोति तत्समम् इदं स्तोत्रं पुण्यबीजं तां सम्पूज्यञ्च यः पठेत् नस्य नागभयं नास्ति तस्य वंशोद्भवस्य च विषं भवेत् सुधातुल्यं सिद्धस्तोत्रं यदा पठेत् पञ्चलक्षजपेनैव सिद्धस्तोत्रो भवे नर सर्पशायि भवेसोऽपि निश्चतं सर्पवाहन इति श्रीब्रह्मवैवत्तपुराणे महेन्द्रकृतं मानसास्तोत्रं सम्पूर्णम्